ओम श्री गुरुभ्यो नमः। हरिः ओम। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिभ्यो सर्वतः स्मृत्वाद्यतिष्ठदशाङ्गुलम् पुरुष एवेदग्नो सर्वं यद्भूतं यच्च भाव्यम् भूतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमातो जाया स्वपूरुषः तादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध उदयपुरुषः पादोऽसेहा भवत्पुनः ततो विश्वं जगरामस्यासनानसने अभि ततो विराजजायत विराजो अधिपूरुषः स जातो अद्यरिचत पश्चात् भूमिमथो पुरः तस्मादज्ञा सर्वभूतः संवृतं वृषराज्यं पशुस्ताकृत्रेवायव्यानारण्याग्राम्याश्चरे तस्मादज्ञा सर्वभूतः सामानि जज्ञिरे छन्दांसि जज्ञिरे तस्माद्यजुस्तस्माद्जायत तस्मादश्वा अजायन्त एकेजो भयादतः गावो अजज्ञिरे तस्माज्जाता अजावयः तय्यज्ञं वरेधिरोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यं ऋषयश्चरे तत्पुरुषं जगदुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्यः कृतः ओरोदस्य वैश्यः पद्भ्यां शूद्रो अजायत चन्द्रमा मनसो जातो चक्योः शौर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शेष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकात् अगमयन् चतुर्मुखेण हविखा देवायज्ञमकन्वत वसन्तो शासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तशमिधः कृताः देवाय यज्ञं धन्वाना अबधन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवा।